ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयतितरतश्चार्चेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते द्रगतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरघोरसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेति तन्मयतयोतरवो विनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षितां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुर असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परब्रह्म भासतां पुरुषोत्तमा। भूतेर्महद्भुर्य इमा पुरो विभुर्निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वचांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेवते तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। अध अष्टादशोऽध्यायः। श्रीशुक उवाच प्रश्नेस्तु पत्नी सविदुः सावित्रीं व्याकृतिं त्रयीम् अग्निहोत्रं पशुं सोमं चादुर्स्मास्यं मखामहन् सिद्धिर्भगस्य भार्याङ्ग महिमानं विभुं प्रभुम् आशिषं च वरारोहां कन्यां प्रासूदसुव्रतां दादुकुकुसिनी वाली रागा चानुमतिस्तदा सायं दर्शमदप्रातः पूर्णमासमनुक्रमात् अग्नीन् पूरीष्यानादत्त क्रियायां समनन्दरक चर्षणी वरुणस्यासीद् अस्यां यस्यां जातो भृगुः पुनः वात्मीकिश्च महायोगी वत्नीकाकभवत् किल अगस्त्यश्च वसिष्ठश्च मित्रावरुणयो ऋषि रेदसिषिश्च दुःखुम्बे उर्वश्या सन्निधौ द्रुतं रेवत्यामिद उत्सर्गम् अरिष्टं पिप्पलं व्यतात् पौलोम्यामिन्द्र आदत्त त्रीन् पुत्राणि दिनश्रुतं जयन्दर्षभं ताद तृतीयं मीडुषं प्रभुः उरुक्रमस्य देवस्य मायावामनरूपिणः कीर्तौ पत्न्यां बृहश्चोग तस्यासन् सौभगादयः तत्कर्मगुणवीर्याणि काश्यपस्य महात्मनः पश्चाद्वक्ष्यामहे दिद्यां यदा व अवतातराहस अधः कश्यपदायादान् दैतेयान् कीर्तयामि ते यत्र भागवतः श्रीमान् प्रह्लादो बलिरेव च दिदेर्द्वावेव दायादौ दौत्य दानवदन्दिदौ हिरण्यकशपुर्नाम हिरण्याक्षश्च कीर्तितौ हिरण्यकशिपोर्भार्या कया दुर्नाम दानवी जम्बस्य तनया दत्त सुषुवे चतुरः सुदान् संह्लादं प्रागनुह्लादं ह्लादं प्रादमेव च तत्स्वकासिंहिका नाम राहुं विप्रचितो ग्रहीत् शिरोहरद्यस्य हरिश्चक्रेण पिबतो मृदं संह्लादस्य कृतिर्भार्या सूदपञ्चजनं ततः ह्लादस्य दमग्निर्भार्या सूदवादापि बिल्वलं योगस्त्यायत्वदीयतये चेतातापि मिल्वलः अनुह्लादस्य सूर्म्यायां बष्कलो महिषस्कदा विरोचनस्तु प्राह्लादिर्देव्यास्तस्या भवद्बलिः बाणज्येष्ठं पुत्रशदम् अशनायां तदोऽभवत् तस्यानुभावसुश्लोकः पश्चादेवाभिदास्यदे बाण आराध्य गिरिशं लेभे तद्गणमुख्यतां यत्पार्श्वे भगवानास्ते ह्याद्याभिपुरपालकः मरुतश्च दिदे पुत्रा चत्वारिंशन्नवाधिकाः त
आसन्न प्रजा सर्वे नीता इन्द्रेण सात्मदां राजोवाच कथं त आसुरं भावम् अपोह्यल्मौल्पितत्तिकं गुरो इन्द्रेण प्रापिता सात्म्यं किं तत्साधु कृतं हितैः इमे श्रद्धदते ब्रह्मन् ऋषयो हि मया सख परिज्ञानाय भगवं तन्नो व्याख्यातुमर्हसि सूत उवाच तद्विष्णुरातस्य सबादरायणीर्वजो निशम्यादृतमल्पमर्तवल् सभाजयन् सन्निभृतेन चेतसा जगादसत्रायण सर्वदर्शनक श्रीशुक उवाच हतपुत्रदिदिशक्रपाश्नीग्राहेण विष्णुना मन्युना शोकदीप्तेन ज्वलन्ती पर्यचिन्तयत् कदानुपातृहन्तारम् इन्द्रियाराममुल्बणम् अक्लिन्नहृदयं पापं कादयित्वा शये सुखं कृमिभिर्भस्मसन्न्यासीद् यस्येषाभिहितस्य च भूतदृक्तत्कृते स्वार्थं किं वेद निरयो यतः आशासानस्य ते सस्येदं ध्रुवन्मुन्नतचेतसः मदशोषक इन्द्रस्य भूयादेन सुदोहिने इति भावेन सा भर्तुर् आचचारा सकृत्प्रियं शुश्रूषायानुरागेण प्रश्रयेण दमेन च भक्त्या परमया राजन् मनोज्ञैर्वल्गुभाषितैः मनोजग्राहभावज्ञ सुस्मितापाङ्गवीक्षणैः एवं स्त्रिया जडीभूतो विद्वानभिविदग्धया बाढमित्याकविवशो न तच्चित्रं हि योषिति विलोक्यैकान्तभूतानि भूतान्यादौ प्रजापतिः स्त्रियं चक्रे स्वदेर्हा यया पुंसामधिर्हृता एवं शुश्रूषितस्ताद् भगवान् कश्यपस्त्रिया प्रकस्य परमप्रीतो दिदीमाहाभिनन्द्य च कश्यप उवाच वरं वरय वामोरु प्रीतस्तेऽहम् अनिन्दिते स्त्रिया भर्तरि सुप्रीते कक्काम इह चागमः पतिरेव हि नारीणां दैवतं परमं श्रुतं मानसः सर्वभूतानां वासुदेव श्रियपतिः स एव देवतालिङ्गैर्नामरूपविकल्पितैः इज्यते भगवान् पुंभिः स्त्रीभिश्च पतिरूपदृक् तस्मा पतिव्रता नार्यक श्रेयस्कामा सुमध्यमे यजन्त्येनन्यभावेन पतिमात्मानमीश्वरं सोऽहं त्वय्यार्चितो भद्रे ईदृग्भावेन भक्तितः तत्ते साम्पदये कामम् असीतानां सुदुर्लभं दिदिरुवाच वरदो यदि मे ब्रह्मन् पुत्रमिन्द्रगणं वृणे अमृत्युं मृतपुत्राहं येन मे खातितौ सुतौ निशम्य तद्वचो विप्रो विमना पर्यदप्युत अको अधर्मसुमह्या नद्य मे समुपस्थितः अको अन्त्येद्रिया रामो योषिन्मय्ये ममायया गृही चेदा कृपण परिच्छ्ये नरके ध्रुवं कोदिक्रमोऽनुवर्तन्त्या स्वभावं मिह योषितः दिक्मां पदाबुधं स्वार्थे यदकं त्वज्जितेन्द्रियः शरत्पद्मोत्सवं वक्त्रं वपश्च श्रवणामृतं हृदयं क्षुरदाराभं स्त्रीणां को वेदचेष्टितं न हि कश्चित् प्रियस्त्रीणाम् अञ्जसा स्वाशिदात्मनां पदिं पुत्रं प्रातरं वा घ्नत्यर्थे खादयन्ति च प्रतिश्रुतं ददामीति वजस्तन्न मृषा भवेत् वदं नार्हति चेन्द्रोऽपि तत्रेदुमुल्पकल्पते इति सञ्चिन्त्य भगवान् आरीजकुरुनन्दन उवाच किञ्चित् कुपिता आत्मानं च विगर्हयन् कश्यप उवाच पुत्रस्ते भविता भद्रे इन्द्रका देव बान्धवः संवत्सरं व्रतमिदं यद्यज्ञो धारयिष्यसि दिदिरुवाच धारयिष्ये व्रतं ब्रह्मन् ब्रूहि कार्याणि यानि मे यानि चैक निषिद्धानि न व्रतं घ्नन्ति यानि तु कश्यप उवाच न हिंस्याद्भूतजातानि न शपेनानृतं वदेत् न छिन्द्या न करोमाणि न पृश्येद्यमङ्गलं नाप्सुस्नाया न कुल्प्येद न सम्भाषेद दुर्जनैः न वसीदादौदवासस्रजं च विधृतां क्वचित् नो चिष्टं चण्डिकान्नं च सामिषं वृषलाकृतं भुञ्जीतोद्यज्ञया दुष्टं पिबेदञ्जिललाप्तपः नो चिष्टा स्पृशसलिला सन्ध्यायां मुक्तमूर्धजा अनर्चिता संयदवङ्ना संविदा बहिश्च येद् नादौ दपादा प्रयदा नार्द्रपानो उदक्षिराः शयीदनापर्याङ्नैर्न नग्ना न च सन्ध्ययोः दौतवास सुजिन्नित्यं सर्वमङ्गलसंयुधा पूजयेत् प्रातराशाद् प्रागो विप्रान् श्रियम् अच्युतं स्त्रियो वीरवती चेत् स्रगन्धबलिमण्डनैः
पदिं चार्च्योपदिष्टयदा ध्यायेत्कोष्ठगदं च कृतं संवत्सरं पुंसवनं व्रतमेतदविप्लुतं धारयिष्यसि चेदुभ्यं शक्रकाभविदासुदः बाढमित्यभिप्रेत्यार्थ दीदीजा जन्महामनाः काश्यपं गर्भमादत्त व्रतं चाञ्चो ददारथ मातृश्वसुरभिप्राय इन्द्र आज्ञायमानद शुश्रूषेणानश्रमं स्तां दिदि पर्यचरत्कविः नित्यं वनात् सुमनसः फलं मूलः समिल्कुशान् पत्राङ्गुरमृदोपश्च काले काल उपाहरत् एवं तस्या व्रतस्थाया व्रतच्छिद्रं हरिर्नृप प्रेप्सु पर्यच्चरज्जिग्मो मृगकेवं मृगाकृतिः नाद्यगच्छद्व्रतच्छिद्रं तत्परोदं महीपदे चिन्तां तीव्रां गतशक्रः केन मे स्वास्याचिवं त्विह एकदा साधु सन्ध्यायाम् उच्छिष्टा व्रतकर्षिताम् अस्पृष्टव्यार्यदारौक्री सुष्वाभविधिमोहितां लब्ध्वा तदन्तरं शक्रो निद्रापहृतचेतसका दिदे प्रविष्ट उदरं योगेशो योगमायया चकर्तः सप्तदा गर्भं वज्रेण कनकप्रभं रुदन्तं सप्तदैकैकं मारोदीरिदिरान् पुनः ते तमोजूपाड्यमानाः सर्वे प्राञ्जलयो नृप नो जिज्ञां ससि किमिन्द्र भ्रातरो मरुदस्तव मा भैष्टभ्रातरो मह्यं यूयमित्याह कौशिकः अनन्यभावन् पार्षदानाम् आत्मनो मरुदां गणान् नममारदिदे गर्भः श्रीनिवासानुकम्पया बहुधा कुलीचक्षुर्नो द्रौण्यस्त्रेण यदा भवान् सकृष्ट्वादिपुरुषं पुरुषो यादि साम्यदां संवत्सरं किञ्चिदूनं दित्यायदरिरर्चितः सजूरीन्द्रेण पश्चाच्छद् देवस्ते मारुदो भवन् व्यपोह्यं मातृदोषं ते हरिणा सोमभाकृताः दिदीरुद्धाय ददृशे कुमाराननलप्रभान् इन्द्रेण सहितान् देवी पर्यतुष्यति नन्दिताम् अदेन्द्रमोहत्तदाहम् आदित्यानां भवाभयापहम् अपत्यमिच्छन्त्यजरं व्रतं मेधस्तु दुष्करम् एकसङ्कल्पितपुत्र पुत्रः सप्त सप्ता भवन् कदं यदि ते विदितं पुत्र सत्यं कथय मामृषा इन्द्र उवाच अम्बतेकं व्यवसितम् उपधार्यागतोऽधिकं लब्धान्तरोचितं गर्भम् अर्धबुद्धिर्न धर्मवेत् कृतो मे सप्तदा गर्भ आसन् सप्त कुमारकाः ते बीचैककशो भृक्नाः सप्तदानाभिममृरे ततस्तत्परमाश्चर्यं वीक्ष्याद्या वसितं मया महापुरुषपूजायाः सिद्धिकाप्यनुशग्निनी आराधनं भगवद ईहमाना निराशिषः ये तु नेच्यन्त्यपि परं ते स्वार्थकुशला स्मृताकाम् आराध्यात्मपदं देवं स्वात्मानं जगदीश्वरं को वृणीदस्गुणस्पर्शं बुद्धस्या नरकेऽपि यत् तदिदं मम दौर्जन्यं बालिशस्य महीयसी क्षन्तुमर्हसि मादस्त्वं दिष्ट्या गर्भो मृदोदितः श्रीशुक उवाच इन्द्रस्तयाभ्यनुज्ञात शुद्धभावेन तुष्टया मरुद्भिः सकतां नत्वा जगामत्रिदिवं प्रभुः एवं ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि मङ्गलं मरुदां जन्म किं भूयः कथयामि ते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे मरुदुत्पत्तिकथनं नाम अष्टादशोऽध्यायः सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द. Thank you.